पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इदानीं षोडश अध्यायस्य दशमश्लोकात् आरभ्य पारायणं भवति। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्रीभगवानुवाच काममाश्रित्य दुष्पूरं दम्भमानधनान्विताः मोहात् गृहीत्वा सत्क्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्त्यामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशदैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यानेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः अनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः शब्दाः धनमानधनान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः। धन्यवादः। अस्तु इदानीं श्लोकः 17 18 द्वयोः श्लोकयोः भगवान् श्रीकृष्णः किम् उक्तवान् इति पश्यामः। आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नामयज्ञैः ते दम्भेन अविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः आत्मपरदेहेषु प्रद्विषन्तो अभिसूयकाः। अत्र पुनः असुरगुणसम्पन्नाः कीदृशं चिन्तयन्ति ते किं किं कुर्वन्ति इति अत्र भगवान् श्रीकृष्णः वदति। ते किं कुर्वन्ति यजन्ते यज्ञं कुर्वन्ति नाममात्रेण यज्ञं कुर्वन्ति वास्तविक तदपि अविधिपूर्वकं यज्ञं कुर्वन्ति। यथा विधि अनुसृत्य शास्त्र अनुसृत्य ते यज्ञं न कुर्वन्ति। अत्र अहं करोमि अहङ्कारः
अनन्तरं मम हस्ते धनम् अस्ति, मम कीर्तिः अस्ति, अत्र मां पुरस्कृत्य अहं करोमि चेत् कथं भवति? तादृशमेव ते कुर्वन्ति। अतः अत्र विनयभावः नास्ति। यज्ञं यथा शास्त्रेषु उक्तं तथा न कुर्वन्ति, किन्तु स्वकीर्त्यर्थं स्वस्य अहङ्कार प्रतिपादनार्थम् अथवा सर्वं मम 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 इति दम्भकारणात् ते यजन्ते, कुर्वन्ति। ते कीदृशाः इति भगवान् पुनः आवलिं ददाति। आत्मसम्भाविताः, स्वस्य विषये एव चिन्तनम्, आत्मसम्भाविताः, अहमेव सर्वम् अहमेव इति भावयुक्ताः, स्तब्धाः, तत्र एव दृढचित्तम्। अतः विनयभावः एव नास्ति, तादृशः अविनय गुणसम्पन्नाः। अनन्तरम् अहं सर्वम् आत्मविषये एव सम्भाविताः, धन मान मदान्विताः। धनं मान इत्युक्ते अहङ्कारः एव। पुनः अत्र मया कृतम् अथवा मम गौरवं तत्सर्वं मद मान, अनन्तरं मद, तेन कारणेन उत्पन्न यद् अस्ति तद् मदमाश्चर्यम् इति वदामः किल। तादृशगुणसम्पन्नाः अत्र धनकारणात्, इदानीम् अत्र यत्र कुत्रापि अन्वेतुं शक्नुमः। धनकारणात् यज्ञं कुर्वन्ति, स्वस्य मानकारणात्, स्वस्य कीर्तिकारणात् तद् प्रदर्शयितुं यज्ञं कुर्वन्ति। अनन्तरम् अहमेव ग्रेट् इति दर्शयितुं यज्ञं कुर्वन्ति, नाममात्रेण यज्ञं कुर्वन्ति। ते कीदृशाः? तेषां विनयः एव नास्ति, अविनयभूताः। अनन्तरं स्वस्य विषये एव एतद् महत् यदस्ति आसक्तिः अथवा गौरवं, अहं पण्डितः, अहं श्रेष्ठः, तादृशाः। अनन्तरम् अन्यः अहङ्कारम्, अग्रिमश्लोके वदति अहङ्कारम्, अहङ्कारयुक्ताः, बलं, स्वस्य बलं पर्याप्तं, अहं बलवान् इति चिन्तनं, दर्प, दर्प इत्युक्ते पुनः अहङ्कारः एव, दर्प, काम, इच्छा, क्रोध, वयं जानीमः, क्रोधविषये अधिकं वयं जानीमः। क्रोध च संश्रिताः, आश्रयभूताः, तदेव तेषाम् आश्रयः कः? कोपाश्रिताः, क्रोधाश्रिताः, दम्भाश्रिताः, तादृश नेगेटिव् गुणयुक्ताः। अनन्तरं माम् आत्म परदेहेषु प्रद्विषन्तः, द्वेषं कुर्वन्ति। कुत्र कुत्र कुर्वन्ति? अन्य कोऽपि अन्यः अस्ति, तत्र दोषं पश्यन्ति, निन्दनं कुर्वन्ति, तिरस्कारं कुर्वन्ति। यत् अस्माकं मयि अस्ति तदेव तत्र अस्ति, सः अपि ईश्वरः, ईश्वरस्य स्वरूपम् इति भावः एव न भवति। अतः परदेहेषु तेषां निन्दनम् अस्ति। केवलं परदेहेषु वा, स्वस्येपि, स्वस्य हृदये ईश्वरः अस्ति इति तेषां चिन्तनमेव नास्ति। अतः स्वस्य निन्दनमपि भवति। अतः स्वस्य विषये अपि यदा किमपि गौरवं नास्ति, अतः अहङ्कारः एव अस्ति, ईश्वरभावः नास्ति। अन्येषां कृतेपि तादृश किमपि, सः अपि ईश्वरः, ईश्वरस्य स्वरूपं, सृष्टिः, अतः तस्य आदरः, तस्य निन्दनं न करणीयं, तादृश किमपि नास्ति। अनन्तरं असूयकाः, असूयन्ति ते। किमपि उत्तमगुणः अस्ति वा, तद् तस्य विषये न पश्यन्ति, एक दोषः अस्ति तदेव पश्यन्ति। असूयायुक्ताः, तादृशाः असुरगुणसम्पन्नाः किं कुर्वन्ति? नाममात्रेण यज्ञं कुर्वन्ति। अतः तस्य किमपि फलं न भवति। स्वस्य कीर्त्यर्थं यथा उक्तं तथा न,
अनन्तरं विनयरहित किमपि एक यज्ञः वा कार्यं भवति चेत् अनन्तरं स्वस्य ख्यातिनिमित्तं स्वस्य सेल्फ् एतत् कुर्वन्ति चेत् तत्र किमपि प्रयोजनं नास्ति इति भगवान् श्रीकृष्णः उक्तवान्। अस्तु, इदानीं वयं भाषाप्रवेशपुस्तकं स्वीकुर्मः। अद्य 24 पाठः। तुमुन् तुमुन् प्रत्ययान्तानि। तुमुन् एक प्रत्ययः, तुमन्त पदम् अव्ययम्। कृत् कृत् इत्युक्ते कः अर्थः? तुमुन् एक कृत् प्रत्ययः। कृत् प्रत्ययस्य अर्थः कः? धातोः परे वयं योजयामः। धातोः परे एक प्रत्ययं वयं योजयामः। सः प्रत्ययः कृत् प्रत्ययः। अनन्तरं यदा धातोः परे कृत् प्रत्ययं वयं योजयामः, पुनः प्राप्तिः किम् इत्युक्ते प्रातिपदिकप्राप्तिः भवति। अतः प्रातिपदिकप्राप्तिः भवति। तदनन्तरं तत्र सुप् योजयामः। सुप् योजयित्वा नामपदानां प्राप्तिः भवति। अस्तु, इदानीं तुमन्तपदानि अपि सुबन्तपदानि एव, सुबन्तः एव। किन्तु सुप् अत्र किं भवति? अधः अस्ति, तस्य आविष्कारः न भवति। अत्र वयं जानीमः 21 सुप्रत्ययाः सन्ति, किन्तु पठितुम् इति एक तुमन्तपदम् अस्ति। पट् धातु, पुनः अत्र तुमुन् इति एक प्रत्ययं वयं योजयामः। सिद्धिः भवति पठितुम्। अनन्तरं यद्यपि प्रातिपदिकं परे सुप् प्रातिपदिकस्य तु प्रयोगः न भवति वाक्येषु, अतः सुप् योजनीय। सुप् योजयामः, 21 सुप् योजयतु, तस्य रूपपरिवर्तनमेव न भवति। सुप् योजयित्वा प्रथमाविभक्ति सुप् भवतु, द्वितीयाविभक्ति सुप् भवतु, बहुवचन सुप् भवतु, तृतीयाविभक्ति एकरूपमेव तिष्ठति। अतः तदेव अव्ययम् इति वदामः। अव्ययमपि एक सुबन्तमेव, एक नामपदमेव। किन्तु सुप् प्रभावः न दृश्यते, तावदेव। सर्वत्र अण्डर्प्ले करोति सुप्। इदानीं किमर्थं तुमन्तं? तद् किं कार्यं करोति? उद्देशं सूचयति। तुमन्तपदम् उद्देशं सूचयति। बालकः पठितुं विद्यालयं गच्छति। बालकस्य विद्यालये गमनं भवति, तस्य उद्देशः कः? पठनमेव। क्रीडितुं विद्यालयं गच्छति वा? न, क्रीडितुं क्रीडाङ्गणं गच्छति। इदानीं बालकः क्रीडाङ्गणं किमर्थं गच्छति? तस्य उद्देशः कः? अत्र क्रीडा एव उद्देशः, पठनम् उद्देशः अस्ति वा तत्र? न, पठितुं बालकः विद्यालयं गच्छति, क्रीडितुं बालकः क्रीडाङ्गणं गच्छति। अतः तुमन्तं किं सूचयति इत्युक्ते उद्देशः कः इति सूचयति। अनन्तरम् इदानीम् एकं वैशिष्ट्यमस्ति। बालकः पठितुं विद्यालयं गच्छति, बालकः पठनाय विद्यालयं गच्छति, बालकः पठनार्थं विद्यालयं गच्छति। अत्र पश्यतु, भिन्नभिन्नरीत्या वयं वक्तुं शक्नुमः। अत्र तुमुन् उपयुज्य अपि वाक्यं भवति, पठितुं विद्यालयं गच्छति। समानार्थे बालकः पठनाय विद्यालयं गच्छति, अनन्तरं बालकः पठनार्थं विद्यालयं गच्छति। अर्थभेदः न भवति, किन्तु भिन्नभिन्नपदानां प्रयोगः भवति। अस्तु, एतत् सर्वं यदपि वयं प्राक्सोपाने अभ्यासं कृतवन्तः एव। तुमन्तरूपाणि भवन्ति, अनन्तरम् अव्ययानि एव, तुमन्तपदानि अव्ययानि। अतः तस्य रूपपरिवर्तनं न भवति। एकवचने वा, द्विवचने वा, बहुवचने वा, अनन्तरं प्रथमाविभक्ति द्वितीयाविभक्ति सर्वत्र समानरूपं स्वीकरोति। अग्रे इदानीं पुस्तके किम् अस्ति इति वयं एकवारं पश्यामः। अत्र शिक्षकः अस्ति, अनन्तरं छात्राः सन्ति।
अनन्तरम् अत्र लता मोहन इत्यादयः छात्राः अपि सन्ति। अत्र सम्भाषणं श्रीमन् अद्य भवान् अत्र एक दोषः अस्ति। अद्य भवान् किं पाठयति? भवान् इति करेक्ट् कुर्वन्तु। श्रीमन् अद्य भवान् किं पाठयति? एक छात्राः पृच्छन्ति शिक्षकं। शिक्षकः वदति यूयं किं पठितुम् इच्छत? छात्राः वयं संस्कृतसम्भाषणविषये ज्ञातुम् इच्छामः। अत्र पश्यतु सर्वं तुमुन्तपदानि। ज्ञातुं, पठितुं। किं ज्ञातुम् इच्छत? अहं श्रुतवती यत् संस्कृतेन अपि सम्भाषणं कर्तुं शक्यते। सम्भाषणं कर्तुं, तुमन्तपदं कर्तुं शक्यते। एवं भवितुं न अर्हति। अहं विश्वसितुं न शक्नोमि। ओहो, लता सत्यम् उक्तवती। लता एका छात्रा सत्यम् उक्तवती। समीपे एव एकं सम्भाषणशिबिरं प्रचलति। द्रष्टुम् इच्छत किम्? आम् श्रीमन्, अहं किञ्चित् प्रष्टुम् इच्छामि। पृच्छ। ये संस्कृतं पठितुं लेखितुं च जानन्ति तेषामेव तत्र प्रवेशः भवति किम्? न भोः, तथा नास्ति। तत्र यः किञ्चिदपि संस्कृतं न जानाति सः अपि प्रवेष्टुम् अर्हति। श्रीमन् सम्बोधनं। श्रीमन्, वयं सर्वेपि तत्र गन्तुम् उत्सुकाः स्मः। स्वागतं। श्वः गमिष्यामः। पश्यतु, अस्मिन् सम्भाषणे कति तुमन्तपदानि सन्ति? पठितुं, ज्ञातुं, कर्तुं, भवितुं, विश्वसितुं, द्रष्टुं, प्रष्टुं, लेखितुं इति, प्रवेष्टुं, गन्तुम् इति बहु पदानि, तुमन्तपदानि सन्ति। अत्र एकः अभ्यासः अस्ति। यूयं किं पठितुम् इच्छत? अत्र लेखम् आधारीकृत्य अत्र उत्तरं दद्मः। यूयं किं पठितुम् इच्छत? अत्र किं लिखितमस्ति? तद् दृष्ट्वा अत्र पूरयामः। सम्भाषणं किं संस्कृतेन कर्तुं शक्यते? पूरयतु। अत्र वाक्ये अस्ति। अहं विश्वसितुं न शक्नोमि। विश्वसितुं तद् पदं न जानाति। विश्वासं कर्तुं क्रीडातु अस्माकं सर्वदा साहाय्यं करोति। विश्वासं कर्तुं न शक्नोमि अथवा विश्वसितुं न शक्नोमि। किञ्चित् प्रष्टुम् इच्छामि। ये संस्कृतं पठितुं लेखितुं च जानन्ति तेषामेव तत्र प्रवेशः भवति किम्? सः अपि प्रवेष्टुम् अर्हति। अहम् अत्र रिक्तस्थानेषु उचितपदानि अत्र लेखतः स्वीकृत्य अत्र स्थापितवान्। भवन्तः अपि कर्तुं शक्नुवन्ति। अत्यन्तं सुलभविषये अस्माकं सम्भाषणस्य वैशिष्ट्यविषये अत्र अस्ति, लिखितमस्ति। अत्र तुमन्तपदम् अत्र लिक्, लेखितुं मध्ये मध्ये इडागमः भवति, कुत्रचित् इडागमः न भवति। गायति, गातुं, तत्र इडागमः ई न श्रूयते। इडागमः इति ई न श्रूयते। अनन्तरं पट्, तुमुन्, अत्र इकारः श्रूयते मध्ये। पठितुम् अत्र वयं जानीमः कुत्रचित् इकारः श्रूयते, कुत्रचित् इकारः न श्रूयते, इकारः विनापि भवति। ये सर्वम् अभ्यासेन भवति। अत्र व्याकरणरीत्या अहं कथं जानामि सर्वं न चिन्तनं न करोतु। इच्छा अस्ति चेत् शक्यते एव। तद् तादृशगभीरविषये अत्र सम्भाषणार्थं ज्ञानार्थं न आवश्यकम्। अतः इदानीं वयं किं कुर्मः?
यथा पुस्तके लिखितं तद् पठित्वा पुनः पुनः तादृशवाक्यानि उक्त्वा अभ्यासं कुर्मः चेत् पर्याप्तं। लिखति लेखितुं, खादति खादितुं, क्रीडति क्रीडितुं, चलति चलितुं, धावति धावितुं, जानाति ज्ञातुं, हसति हसितुं, ददाति दातुं, तिष्ठति स्थातुं, पश्यति द्रष्टुं, गच्छति गन्तुं, गायति गातुं, शृणोति श्रोतुं, नयति नेतुं, आनयति आनेतुं, प्रविशति प्रवेष्टुं, विस्मरति विस्मर्तुं, उन्नयति उन्नयति उन्नेतुम्, उत्तिष्ठति उत्थातुम्, उत्तिष्ठति उत्थातुम्, उन्नयति उन्नेतुं, नयति उन्नेतुम्, अनुकरोति अनुकर्तुम्, आकर्षति आक्रष्टुम्, वदति वदितुं, वदति वदितुं, किन्तु सामान्यतया वयं वदितुम् इति न वदामः, सः वक्तुम् इच्छति इति वदामः। वदति वदितुं, वक्ति वक्तुं, धातु भिन्न, वद् धातु वच् धातु समानार्थे भवति। युध्यति योद्धुं, चिन्तयति चिन्तयितुं, भक्षयति भक्षयितुं, भोजनं भक्षणं तदेव भक्षणं भवति, भक्षयति भक्षयितुं, दहति दग्धुं, नृत्यति नर्तितुं, दण्डयति दण्डयितुं, तुमन्तरूपाणि। अत्र क्रियापदानि, क्रियापदानां तुमन्तरूपाणि दत्तानि। तुमन्तरूपस्य प्रयोगेन वाक्यद्वयम् एकं वाक्यं कृत्वा लिखन्तु। वाक्यद्वयम् अस्ति, तुमन्तपदम् उपयुज्य एकवाक्यं करोतु इति अत्र अभ्यासः। धावकः धावति क्रीडाङ्गणं गच्छति, यः धावति सः धावकः। धावकः धावितुं क्रीडाङ्गणं गच्छति, धावकः क्रीडाङ्गणं गच्छति, उद्देशः कः? उद्देशः अत्र तुमन्तं स्वीकरोति, अतः धावितुं क्रीडाङ्गणं गच्छति। बालकः पठिष्यति पुस्तकं स्वीकरिष्यति, बालकः पठितुं पुस्तकं स्वीकरिष्यति। अत्र पश्यतु, धावति वर्तमानकाले अस्ति, तत्र धावितुं तुमन्तं, पठिष्यति लृट् मध्ये अस्ति, पुनः तत्र तुमन्तं पठितुमेव, अत्र भेदः न भवति, केन कारणेन अव्ययम्। अनन्तरं शिशुः चलितवान् प्रयत्नं कृतवान्, शिशुः चलितुम्, अत्र भूतकालार्थे अस्ति क्रिया, तुमन्तं समानमेव, शिशुः चलितुं प्रयत्नं कृतवान्। मातरः अर्चिष्यन्ति मन्दिरं गमिष्यन्ति, मातरः अर्चितुं मन्दिरं गमिष्यन्ति। भ्राता जलम् अपिबत् पाकशालाम् अगच्छत्। इदानीं पश्यतु, अत्र वर्तमानकालवाक्यमस्ति, अनन्तरं भविष्यत्कालवाक्यमस्ति, अनन्तरं भूतकालकृदन्तवाक्यमस्ति, अनन्तरं भूतकाल लङ् लकारवाक्यमस्ति। भिन्नभिन्नरीत्या अत्र वाक्यानि दत्तानि, सर्वम् एकवारं पश्यति चेत् वयम् अवगन्तुं शक्नुमः। अत्र पश्यतु, भ्राता जलम् अपिबत्, इति लङ्रूपं, पाकशालाम् अगच्छत्, लङ्रूपं भवतु, पुनः अत्र पातुमेव भवति, भ्राता जलं पातुं पाकशालाम् अगच्छत्। अस्तु, अग्रिमपुटे, ते वैज्ञानिकाः भविष्यन्ति सम्यक् पठिष्यन्ति, ते वैज्ञानिकाः भवितुं सम्यक् पठिष्यन्ति। भवन्तः इतः परं कर्तुं शक्नुवन्ति एव, सैनिकाः युध्यन्ति रणाङ्गणं गच्छन्ति, सैनिकाः योद्धुं रणाङ्गणं गच्छन्ति, वक्ता अवदत्
सभाम् अगच्छत्। अत्र अवदत् वद् धातु, अतः वक्ता, वक्ता इति भाषणकारः, वक्ता वदितुं सभाम् अगच्छत्। किन्तु वक्ता वक्तुं सभाम् अगच्छत् इति लिखामः चेत् अपि वयं स्वीकुर्मः, समानार्थे भवति इति कारणात् वयं स्वीकुर्मः, तद् दोषः इति न वदामः। सामान्यतया वयं सम्भाषणेषु वक्तुम् इति प्रयोगं कुर्मः अधिकतया। किन्तु वद् धातु इति कारणात् अत्यन्तं शुद्धं, व्याकरणरीत्या शुद्धं तुमन्तं वदितुं, किन्तु समानार्थे वक्तुम् इति अस्ति इति कारणात् वक्तुम् इति अत्र वयं लिखामः चेत् दोषाय न भवति। युवत्यः गायन्ति मञ्चे तिष्ठन्ति, युवत्यः गातुं मञ्चे तिष्ठन्ति। अभियन्ता भवनं निर्माति मानचित्रं लिखति, मानचित्रं ड्राइङ्ग् निर्माणं कर्तुम्। अभियन्ता, अभियन्ता इत्युक्ते अभियन्तृ ऋकारान्तपदम्, इंजिनियर्। अभियन्ता भवनं निर्मातुं मानचित्रं लिखति। रामस्य सेना लङ्कां गच्छति सेतुं निर्माति, लङ्कां गन्तुं, रामस्य सेना लङ्कां गन्तुं सेतुं निर्माति। भगिन्यः चाकलेहं खादन्ति आपणं गच्छन्ति। उद्देशः, आपणगमनस्य उद्देशः कः? चाकलेहं खादितुम्, अतः तुमन्तं भवति। चाकलेहं खादितुम् आपणं गच्छन्ति। अन्य एकः अभ्यासः अस्ति, उदाहरणं दृष्ट्वा वाक्यानि रचयतु। सः गच्छति, अत्र भ्रमणम् एकैकपदं दत्तमस्ति रक्तवर्णे, तत् सर्वं किं करोति, तत् तुमन्तं करोतु तावदेव। सः भ्रमितुं गच्छति, शिशवः केलितुम् इच्छन्ति, त्वं पठितुं प्रयत्नं कुरु, भवन्तः गन्तुं शक्नुवन्ति, आवां मालां रचितुं वाटिकां गच्छावः, युवाम् अर्चितुं कुत्र गच्छतः, वध्वः बहुवचने अस्ति, वध्वः क्रेतुं विपणिं गमिष्यन्ति। तत्र पश्यतु, क्रयणार्थं तत्र क्रेतुं, क्रयणाय भवति चेदपि क्रेतुम् इति भवति। प्रतिनिधयः चर्चार्थम् आगच्छन्, चर्चार्थं चर्चितुं। भवती गीतं श्रवणार्थं किं करोति? भवती गीतं श्रोतुं किं करोति? तुमन्तं, श्रु धातोः श्रोतुं। भोजनं चर्वणार्थं दन्ताः आवश्यकाः, भोजनं चर्वितुं, चर्व धातु, चर्वितुं दन्ताः आवश्यकाः। अन्य एकः अभ्यासः अस्ति अग्रिमपुटे, अत्र बालिका अस्ति, गच्छति, मध्ये सर्वं तुमन्तपदेन पूरयामः। खादति, अत्र खादितुम्, उपाहारगृहं गच्छति, बालिका भ्रमति, बालिका भ्रमितुं काश्मीरं गच्छति, बालिका अर्चति, अर्चितुं मन्दिरं गच्छति, बालिका पठितुं विद्यालयं गच्छति, बालिका पत्रं प्रेषितुं पत्रालयं गच्छति, प्रेषयति प्रेषितुं, मिलति मेलितुं, बालिका मेलितुं राष्ट्रपतिभवनं गच्छति, स्नातिका भवति, स्नातिका इत्युक्ते ग्राजुएट्, बालिका स्नातिका भवितुं महाविद्यालयं गच्छति। रसं महोदय फॉर प्रेष धातु प्रेषयितुं न भवति वा? इस् इट् प्रेषितुं भवति वा? प्रेषितुं, प्रेषयितुम् अपि शुद्धं, तद् निच् रूपे भवति। अस्तु महोदय, अस्तु। द्वयमपि यदा
निच् रूपं स्वीकरोति प्रेषयितुम् अस्तु महोदय, अस्तु निच् नास्ति चेत् प्रेषितुम् अस्तु महोदय। अनन्तरं रसं पास्यति बालिका रसं पास्यति रसं पातुम् आपणं गच्छति क्रेष्यति बालिका क्रेतुं विपणिं गच्छति किमपि क्रेतुम् इच्छति क्रेतुं विपणिं गच्छति लेखिष्यति बालिका लेखितुं प्रकोष्ठं गच्छति लेखितुं प्रकोष्ठं गच्छति अत्र तुमन्तपदानि उपयुज्य अत्र पूरयन्तु इति अत्र अभ्यासः अस्ति अनन्तरम् अग्रे गच्छामः इदानीं तुमन्तपाठः समाप्तः अतः पुनः एकः अव्ययम् अतः इदानीं वृष्टिः भवति अतः अहं छत्रं नयामि बुभुक्षा अस्ति अतः अहं भोजनं करोमि पिपासा अस्ति अतः अहं जलं पिबामि कार्यालयः अस्ति अतः कार्यालयं गच्छामि कार्यालयं गच्छामि एक कार्यम् अहं जलं पिबामि कार्यं कारणं किं पिपासा अस्ति अतः पूर्वं कारणम् उक्त्वा तदनन्तरं यदा कार्यं वदामः तदा यद् वाक्यं कार्यवाक्यस्य वाक्यात् पूर्वम् अतः इति वयं योजयामः इदानीम् अहं छत्रं नयामि तद् कार्यं किन्तु कारणं किम् अत्र वृष्टिः भवति वृष्टिः भवति अतः अहं छत्रं नयामि इदानीम् अत्र पश्यतु पूर्वम् एकवाक्यम् अस्ति वृष्टिः भवति इति अनन्तरम् अतः अहं छत्रं नयामि इति एकवाक्यम् अस्ति अत्र एकः सम्बन्धः अस्ति कारणकार्यसम्बन्धः अस्ति अनन्तरं कारणं पूर्वम् उक्तमस्ति कार्यं परे उक्तमस्ति तादृशवाक्येषु कार्यवाक्यात् पूर्वम् अतः इति वयं योजयामः स्पष्टम् इदानीं वयम् अत्र पठामः रात्रिः अभवत् अतः चन्द्रः आकाशे उदितः चन्द्रः आकाशे उदितः तदेव कार्यं किन्तु कारणं किं रात्रिः अभवत् दिवा चन्द्रः न उदेति अतः कारणं पूर्वं कार्यम् अनन्तरम् उक्तं चेत् कार्यवाक्यात् पूर्वम् अतः इति अव्ययं वयं योजयामः अत्र एक सम्भाषणम् अस्ति पश्यामः सुबोधः सुरुचिः सुरुचे सुरुचि संबोधनं सुरुचे भवती कुत्र गच्छति किम् आरोग्यं सम्यक् नास्ति आं भ्रातः भ्राता संबोधनं भ्राता आं भ्रातः आरोग्यं सम्यक् नास्ति अतः वैद्यस्य समीपं गच्छामि एवम् अहमपि आगच्छामि वैद्यस्य समीपं किमर्थं किं जातं भगिनी मम पादे पीडा अस्ति अतः अहमपि आगच्छामि तर्हि आगच्छतु भ्रातः शीघ्रं चलाव शीघ्रम् आवां चलाव सुबोधः आगच्छामि उच्चैः पठन्तु जानन्तु च यानं शीघ्रं प्राप्तम् अतः अहं शीघ्रम् आगतः विद्युत् नास्ति अतः व्यजनं न भ्रमति सः सम्यक् पठितवान् अतः विषयं सम्यक् जानाति अस्य मूल्यम् अधिकम् अतः अहं न क्रीणामि परे कार्यं पूर्वं कारणम् उक्तमस्ति अतः
परे विद्यमान कार्यवाक्यात् पूर्वम् अतः इति वयं योजयामः। अवधेयम् यानं शीघ्रं प्राप्तम् अतः शीघ्रम् आगतः। अत्र आगमनकार्यं शीघ्रं यानप्राप्तिः कारणात् एतादृशस्य वाक्यद्वयस्य प्रयोगः यदा भवति तदा यत्र कारणवाक्यं पूर्वम् उच्यते कार्यवाक्यं च अनन्तरम् उच्यते तत्र कार्यवाक्ये अतः इति अव्ययपदं योज्यते। अतः एक अव्ययं सर्वदा अतः एव भवति। यथा अद्य शैत्यम् अधिकम् अस्ति अतः उष्णजलं पास्यामि लिट्। अस्तु अत्र पुनः एक अभ्यासः अस्ति। उचितं कारणवाक्यं कार्यवाक्यं च योजयित्वा लिखन्तु। एक कारणवाक्यम् अस्ति कार्यवाक्यम् अस्ति कारणवाक्यं पूर्वं भवति कार्यवाक्यं परे भवति। तस्मिन् सन्दर्भे कार्यवाक्यात् पूर्वम् अतः इति अव्ययस्य योजनं भवति। इदानीं अत्र वृष्टिः अभवत् अतः सर्वत्र जलमस्ति। सर्वत्र जलमस्ति कार्यं कारणं किं? वृष्टिः भवति। वृष्टिः नास्ति चेत् सर्वत्र जलं भवति वा? अतः कदाचित् वृष्टिः अभवत् तत् कार्यमिति न चिन्तयतु। अत्र यदा वाक्यद्वयं भवति वाक्यद्वयं पठित्वा एव वयम् अवगन्तुं शक्नुमः किमपि कारणम् उक्तं वा इति। अत्र वृष्टिः अभवत् सर्वत्र जलम् अस्ति इति वाक्यद्वयं पठामः चेत् वयम् अवगच्छामः सर्वत्र जलं तस्य कारणं वृष्टिः। अतः वृष्टिः अभवत् कारणवाक्यं कारणम् अनन्तरम् एतत् कार्यवाक्यं कार्यवाक्यात् पूर्वम् अतः कारणं किं? कारणवाक्यं पूर्वे भवति चेत् तत्र परिवर्तनं भवति चेत् अन्य एकः अव्ययः भवति। इदानीं तद् अग्रिमपाठे भवति। इदानीं स्पष्टतया अवगच्छन्तु। अत्र कारणवाक्यं कार्यवाक्यं द्वयमपि उक्तम् अस्ति। कारणवाक्यं पूर्वम् उक्तम् अस्ति परे कार्यवाक्यम् उक्तम् अस्ति। परे यदा कार्यवाक्यम् उक्तं भवति तदा कार्यवाक्यात् पूर्वम् अतः इति अव्ययस्य योजनं भवति। अनन्तरं परिश्रमं करोति अत्र चयनं करणीयम्। अस्माकं साहाय्यार्थं कारणवाक्यं कार्यवाक्यं द्वयमपि दत्तम् अस्ति। अतः इति योजयित्वा अनन्तरं मेलनं करणीयं। परिश्रमं करोति अत्र किं? साफल्यं प्राप्नोति। परिश्रमं करोति अतः साफल्यं प्राप्नोति। सर्वत्र एक कारणकार्यसम्बन्धः अस्ति वयं द्रष्टुं शक्नुमः। विद्युत् अस्ति अतः किमस्ति? व्यजनं भ्रमति। विद्युत् अस्ति अतः व्यजनं भ्रमति। आरोग्यं सम्यक् नास्ति अतः चिकित्सालयं गच्छामि। सत्कार्यं करिष्यसि। सत्कार्यं करिष्यसि अतः कीर्तिं प्राप्स्यसि। धनम् अस्ति अतः निर्धनेभ्यः यच्छतु। अभ्यासः अस्ति अतः सम्यक् संस्कृतेन वदति। अभ्यासः अस्ति अतः सः संस्कृतेन सम्यक् वदति। अनन्तरं विद्युत् नास्ति अतः दीपः न ज्वलति। तक्रम् अस्ति अतः भोजनं तक्रे न करोमि। उत्सवः अस्ति अतः सर्वे सन्तुष्टाः सन्ति। उत्तमम्। ईदृशं भवन्तः अभ्यासं कुर्वन्तु। उत्सवः अत्र एतेषु वाक्येषु किं वाक्यं कारणवाक्यं किं च कार्यवाक्यम् इति लिखन्तु। अत्र चिकित्सालयं गच्छामि अत्र दत्तमस्ति किल? अत्र चिकित्सालयं गच्छामि कार्यवाक्यम्। उत्सवः अस्ति कारणवाक्यं। वृष्टिः अभवत् तत् पुनः कारणवाक्यम्। अभ्यासः अस्ति
अस्ति कारणवाक्यं, व्यजनं चलति कार्यवाक्यं, दीपः न ज्वलति कार्यवाक्यं, विद्युत् नास्ति कारणवाक्यं। केवलम् एकं वाक्यं दृष्ट्वा कार्यवाक्यं वा कारणवाक्यं वा इति वयं वक्तुं न शक्नुमः। अत्र पूर्वं दत्तम् अस्ति, वयं योजितवन्तः इति कारणात् वयं ज्ञातुं शक्नुमः एतत् वाक्यं कारणवाक्यं वा कार्यवाक्यं वा इति। कीर्तिः प्राप्स्यति कार्यवाक्यं, सत्कार्यं करिष्यसि कारणवाक्यं। एतत् सर्वं भवन्तः अभ्यासं कुर्वन्तु। इदानीं फ्लिप् भवति। अत्र कारणवाक्यम् अस्ति, कार्यवाक्यम् अस्ति। पूर्वं यावत्पर्यन्तं वयं किम् अभ्यासं कृतवन्तः, अतः तत्र कारणवाक्यं पूर्वं भवति, कार्यवाक्यं परे भवति। अतः कार्यवाक्यात् पूर्वम् अतः इति अव्ययस्य योजनं भवति। इदानीं फ्लिप् करोतु। कार्यवाक्यम् आरम्भे प्रथमवाक्यं, तदनन्तरं कारणवाक्यं भवति चेत् कारणवाक्यात् पूर्वं यतः इति अव्ययस्य प्रयोगः भवति। इदानीं फ्लिप् भवति। प्रथमवाक्यं कार्यवाक्यं, द्वितीयवाक्यं कारणवाक्यं। तदा कारणवाक्यात् पूर्वं यतः इति अव्ययं योजयामः। उदाहरणं वयं पश्यामः चेत् सम्यक् भवति एव। यतः अपि एक अव्ययं। प्रकोष्ठे अन्धकारः नास्ति यतः दीपः ज्वलति। अत्र कारणं किं? दीपज्वलनकारणात् एव अत्र अन्धकारः नास्ति। अन्धकारः नास्ति इत्युक्ते दीपज्वलनं कारणम्। अतः इदानीं कारणं पृष्ठभागे उक्तमस्ति, आरम्भे कार्यम् उक्तमस्ति। कार्यं किं? प्रकोष्ठे अन्धकारः नास्ति कार्यम्। अतः कारणं यदा उक्तं तदा कारणवाक्यात् पूर्वं यतः। प्रकोष्ठे अन्धकारः नास्ति यतः दीपः ज्वलति। एषा बालिका स्वस्था यतः एषा प्रतिदिनं भ्रमणं करोति। कारणं प्रतिदिनं भ्रमणं करोति इति कारणात् बालिकायाः स्वास्थ्यं सम्यक् अस्ति। एषः बालकः अपि स्वस्थः यतः एषः अपि प्रातः भ्रमणं करोति। अत्र पश्यतु, यतः तु सर्वत्र समानमेव। पूर्ववाक्ये बालिका स्त्रीलिङ्गम्, अनन्तरम् अत्र पुनः बालकः पुल्लिङ्गपदं किमपि भवतु। दीपः न ज्वलति यतः विद्युत् नास्ति। कारणं विद्युत् नास्ति, किन्तु कारणवाक्यं परे अस्ति। अतः कारणवाक्यात् पूर्वं यतः। कार्यवाक्यं पूर्वम् उक्तमस्ति, तत्र किमपि न योजनीयं। दीपः न ज्वलति। अनन्तरम् अहम् अभ्यासं करोमि, कार्यवाक्यं। यतः सम्यक् संस्कृतं वक्तुम् इच्छामि। कारणं किम्? अहं संस्कृतेन सम्भाषणं कर्तुम् इच्छामि, अतः एव अहं किमपि कार्यं करोमि, अभ्यासं करोमि। यतः सम्यक् संस्कृतं वक्तुम् इच्छामि। वयमेव परिवेषणं कुर्मः यतः अद्य अस्माकं पर्यायः अस्ति। पर्यायः इत्युक्ते टर्न्। अत्र अस्माकं एतद् शिबिरेषु भवति किल, एकगणः अद्य परिवेषणं करोति, द्वितीयदिने अन्यगणः परिवेषणं करोति। तादृशं पर्यायरीत्या सर्वेषाम् एकः परिश्रमः भवतु इति कारणात्। अद्य बुधवासरः अस्ति यतः ह्यः मङ्गलवासरः आसीत्। अस्तु, अवधेयम्। अत्र वाक्येषु कार्यवाक्यं प्रथमम् उक्तं, कारणवाक्यं च अनन्तरं। यतः इति अव्ययस्य प्रयोगः कारणवाक्येन सह कृतः अस्ति। उदाहरणम्, अहम् उष्णजलं पातुम् इच्छामि यतः अद्य शैत्यम् अस्ति। प्रश्नः बहु सुलभमेव, वयम् अभ्यासं कृतवन्तः। उदाहरणं दृष्ट्वा अतः स्थाने यतः इति प्रयुज्य वाक्यानि परिवर्तयतु। केवलं फ्लिप्पिङ्ग् करणीयं तावदेव। यानं शीघ्रं प्राप्तम् अतः अहं शीघ्रम् आगतः। अहं शीघ्रम् आगतः यतः यानं शीघ्रं प्राप्तम्। अत्यन्तं सुलभम्। अस्य मूल्यम् अधिकम् अस्ति अतः अहम् इदं न क्रीणामि। अहम् इदं न क्रीणामि
यतः अस्य मूल्यम् अधिकम् अस्ति। अनन्तरं भवतः अभ्यासः अस्ति, अतः भवान् सुन्दरं लिखति। भवान् सुन्दरं लिखति यतः भवतः अभ्यासः अस्ति। ते सदा सत्यं वदन्ति, अतः ते सत्यवादिनः सन्ति। ते सत्यवादिनः सन्ति यतः ते सदा सत्यं वदन्ति। सा सदैव राष्ट्रस्य सेवायां लग्ना, अतः सा राष्ट्रसेविका। सा राष्ट्रसेविका। सा राष्ट्रसेविका यतः सा सदैव राष्ट्रस्य सेवायां लग्ना। नवीनः सम्यक् चित्रं लिखति, अतः सः चतुरः चित्रकारः। नवीनः चतुरः चित्रकारः यतः सः सम्यक् चित्रं लिखति। स्पष्टम्? यतः इति प्रयोगद्वारा वाक्यानि पुनः रचयन्तु। तदपि सुलभमेव। बालाः शीघ्रं विद्यालयं गच्छन्ति यतः तेषां विद्यालये वार्षिकोत्सवः अस्ति। शैत्यकाले जनाः स्वेदकं धरन्ति। स्वेदकं इति स्वेटर्। शैत्यकाले जनाः स्वेदकं धरन्ति यतः तदा बहु शैत्यं भवति। कारणम् उक्तमस्ति। बालाः अपि संस्कृतं वदन्ति यतः बालानां संस्कृतसम्भाषणस्य अभ्यासः अस्ति। विज्ञानशिक्षणे प्रयोगः अनिवार्यः यतः विज्ञानं प्रायोगिकविषयः। प्राक्टिकल् आवश्यकमेव। विज्ञानम् इत्युक्ते ल्याबरेटरी विना विज्ञानपाठः भवति वा? न भवति। बालाः सदैव प्रश्नान् पृच्छन्ति यतः एषः बालानां स्वभावः। कारणं किं? बालानां स्वभावः एव कारणम्। अतः कार्यं किं? सर्वदा तत् किम् इति पृच्छन्ति बालाः। स्पष्टम्? अधो लिखितानि वाक्यानि। क्षम्यतां महोदय, एकः सन्देहः अस्ति। राष्ट्रस्य सेवायां लग्न इत्युक्ते किम्? तत्र कार्यं करोति। लग्नः इत्युक्ते तदेव कार्यम् इति भवति। अभी मूयि पोरद्। ओके ओके तदेव कार्यं। वयं सर्वे संस्कृतकार्ये लग्नाः भवामः। अन्य कार्यम् अस्माकं चित्ते न भवति। अस्तु महोदय, गमगतम्। महोदय, मग्नः लग्नः द्वयमपि समानमेव वा? मग्नः न जले मग्नः भवति। அந்த ஒரு கான்டெக்ஸ்ட்ல வரும். மக்னகன அத்த ஜலம் நாஸ்தி, மக்னக இत्युक्तेपि वयम् अवगच्छामः। इदानीं जलेन मग्नाः, अत्र मग्नाः कार्ये मग्नाः इति अर्थे भवति। अत्र लग्नः इति लग्नं तद् धातु भिन्नं किन्तु समान अर्थे भवति। अस्तु, धन्यवादः। अधोलिखितानि वाक्यानि पठन्तु। काकः जलं न अपिबत्, कटे जलं न्यूनम् आसीत्। युवकाः उत्साहिनः आसन्। वाक्यानि एव पठन्तु इति लिखितमस्ति, अथवा वयं पठामः। अत्र अस्माभिः किमपि कार्यं करणीयम् इति न उक्तमस्ति। अनन्तरं किमपि कार्यं भवितुमर्हति। युवकाः उत्साहिनः आसन्। ते स्वामिनः विवेकानन्दस्य जीवनचरित्रं पठितवन्तः। मयूराः हर्षेण नृत्यन्ति। वर्षाकालः आगतः। सर्वत्र पश्यति एकं कारणम् एकं कार्यं सर्वम् अस्ति। कारणवाक्यमस्ति, कार्यवाक्यमस्ति। उत्साहिनः जनाः शीघ्रं कार्यं कुर्वन्ति। ते चिन्तयन्ति जीवनम् अमूल्यम् अस्ति। इदानीम् उदाहरणानुगुणम् एतेषां प्रश्नानाम् उत्तरं लिखन्तु। काकः किमर्थं जलं न अपिबत्? काकः जलं न अपिबत् यतः घटे जलं न्यूनम् आसीत्। स्पष्टम्? अनन्तरं युवकाः किमर्थम् उत्साहिनः आसन्?
युवकाः उत्साहिनः आसन् यतः ते स्वामिनः किमपि अत्र दत्तमस्ति स्वामिनः विवेकानन्दस्य जीवनचरित्रं पठितवन्तः अनन्तरं मयूराः किमर्थं हर्षेण नृत्यन्ति मयूराः हर्षेण नृत्यन्ति यतः वर्षकालः आगतः उत्साहिनः जनाः किमर्थं शीघ्रं कार्यं कुर्वन्ति उत्साहिनः जनाः शीघ्रं कार्यं कुर्वन्ति यतः ते चिन्तयन्ति जीवनम् अमूल्यम् अस्ति प्रश्नं बहु सुलभमेव अत्र द्विविधा वयं वक्तुं शक्नुमः अस्माकम् इच्छा एकं कारणम् अस्ति अनन्तरम् एकं कार्यं चलति कदाचित् आरम्भे वयं कारणम् उक्त्वा अनन्तरं कार्यं वदामः कदाचित् वयं कार्यम् उक्त्वा अनन्तरं कारणं वदामः ईदृशसन्दर्भौ कुत्र अतः इति प्रयोगः भवति कुत्र यतः इति प्रयोगः भवति बहु सुलभं पुनः पुनः अभ्यासं कुर्मः चेत् वयम् अवगन्तुं शक्नुमः सामान्यतया वदामः अहं खादामि यतः मम बुभुक्षा अस्ति अतः अहं खादामि सहजतया विना चिन्तनेन पदानि अत्र पतन्ति एव चिन्ता मास्तु अनन्तरं बहु गभीरतया चिन्तयामः चेत् अरे अतः वा यतः वा अथवा वाक्यं वदतु सामान्यतया अत्र कथं पदस्य प्रयोगः भवति एव वृष्टिः भवति अतः अहं छत्रं नयामि अत्र विरामः अस्ति अतः अहं क्रीडामि बहु सुलभतया भवति एव अनन्तरं सम्बोधनम् अत्र प्रथमा विभक्ति एव रूपाणि केवलं प्रथमा विभक्ति एकवचने एकपरिवर्तनं भवति द्विवचनपदं समानं भवति सम्बोधने अथवा प्रथमा विभक्ति मध्ये बहुवचनपदमपि समानं भवति प्रथमा विभक्ति रूपम् अनन्तरं सम्बोधनरूपं केवलं एकवचन रूपे एव प्रथमा विभक्ति रूपम् एकं भवति संबोधन रूपं भिन्नं भवति सर्वदा इति न कुत्रचित् समानमपि भवति कुत्र कुत्र भेदः अस्ति इति वयं जानीमः चेत् सामान्य संबोधने कष्टं न भवति तमिळ् भाषायां तादृश संबोधननिमित्तं नामपदस्य परिवर्तनम् इति न भवति किन्तु अत्र आङ्ग्लभाषायामपि नास्ति इति एवं चिन्तयामि किन्तु संस्कृते पदस्य नाम परिवर्तनं भवति यदा उमा भवति चेत् उमा पठति माता उमे अत्र आगच्छ इति वदति उमा अत्र आगच्छ इति न वदति तमिळ् भाषायां तु उमा एव उमा सर्वदा उमा एव उमा एव इति एव माता वदति उमा पठतु அப்படிதான் மாதா சொல்றாங்க உமா பட்டத்தி எல்லாம் அந்த உமா உமா இங்க உமா உமே ஆயிடும் உமா தத்ர பட்டத்தி மாதா உமே अत्र आगच्छ इति वदति उमे संबोधनम् उमा उमे भवति तादृशं बालकः बालकः भवति कृष्णः कृष्ण भवति विसर्गस्य लोपः भवति अकारान्तपुल्लिङ्गे अनन्तरं मयूरः मयूर अनन्तरं इकारान्तः भवति चेत् कविः कवे मुनिः मुने हे मुने कुत्रचित् वयं संबोधनार्थं हे इति पदस्य हे राम रामः रामो रामाः हे राम हे रामो हे रामाः इति भवति किन्तु हे इच्छा अस्ति चेत् वदतु न चेत् न वदतु संबोधने हे इति पदस्य अनिवार्यरीत्या आवश्यकता नास्ति अस्माकम् इच्छानुसारं हे मुकुन्द अत्र आगच्छ वदतु अथवा मुकुन्द अत्र आगच्छ वदतु द्वयमपि शुद्धमेव अनन्तरं मुनिः मुने गुरुः ए गुरो शम्भुः ए शम्भो इति संबोधनं भवति अनन्तरं पिता हे पितः पितः इति संबोधनं भवति अनन्तरं स्त्रीलिङ्गे आकारान्त स्त्रीलिङ्गे अत्र राधा राधे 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 इति राधा राधे संबोधने उमा उमे रमा रमे सीता सीते किन्तु अम्बा भवति चेत् अत्र विशेषरूपम् अम्ब
अम्ब ए अम्ब मां नयतु स्पष्टम् अन्य ए लते मया सह आगच्छ लता भवति चेत् लते भवति तदपि आकारान्त स्त्रीलिङ्गपदं लता रमा अपि आकारान्त स्त्रीलिङ्गपदं रमा रमे उमा उमे अम्ब अपि आकारान्त स्त्रीलिङ्गपदं किन्तु तत्र सम्बोधने लघु परिवर्तनं भवति ह्रस्व भवति अत्र एकारः न श्रूयते ह्रस्व भवति अम्बा अम्ब भवति स्पष्टम् अनन्तरम् ईकारान्त स्त्रीलिङ्गे भवति अत्र ह्रस्व भवति ईकारः दीर्घ ईकारः न भवति सम्बोधने ह्रस्व ईकारः भवति पार्वती ए पार्वती लक्ष्मी लक्ष्मी तादृशं ह्रस्व भवति सरस्वती सरस्वती इति सम्बोधने अनन्तरं माता मातः मातः ए मातः तद् रूपं भवति अन्य वनम् अत्र मन्दिरं न श्रूयते हे मन्दिर हे वन हे मित्र मित्रं प्रथमाविभक्ति एकवचन रूपं मित्र हे मित्र नपुंसकलिङ्गे तादृशं भवति अनन्तरं द्विवचने तु चिन्ता एव मास्तु द्विवचन संबोधन रूपं प्रथमाविभक्ति द्विवचन रूपमेव तादृशमेव बहुवचने संबोधन रूपं बहुवचन प्रथमाविभक्ति रूपमेव अत्र विशेषतया अत्र पठनस्य आवश्यकता एव नास्ति वयम् अवगच्छामः चेत् पर्याप्तम् इदानीम् अभ्यासे किं दत्तम् इति पुस्तके किं दत्तम् इति वयं पश्यामः पठामः अस्तु पश्यन्तु जानन्तु च पुत्री लिख पुत्र लिख मित्र शृणु अत्र पश्यतु पुत्री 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 अभवत् अनन्तरं अत्र दीर्घ ईकारः ह्रस्व ईकारः जातः अनन्तरं पुत्रः विसर्गस्य लोपः जातः संबोधने पुत्र मित्रं मकारस्य लोपः जातः संबोधने मित्र तादृशं कुत्र भेदः अस्ति इति वयं जानीमः चेत् बहु सुलभं भवति अवधेयं संबोधनरूपस्य प्रयोगः सूचनार्थं भवति सामान्यतः एतदर्थम् इति आश्चर्यचिह्नं कुर्वन्ति अल्पविरामस्य कमा कुर्वन्ति वा उपयोगः भवति यथा मित्र सखी पुस्तकेषु सामान्यतया एक आश्चर्यकुरी स्थापयति तत्र पुत्री पुत्र तस्य आवश्यकता नास्ति करोति चेत् करोतु तावदेव संबोधनरूपात् पूर्वं भोः के रे अये इत्यादीनि अपि कदाचित् प्रयुज्यन्ते यथा हे मित्र सामान्य संबोधनानि पुरुषम् उद्दिश्य मित्र हे मित्र अथवा महिलाम् उद्दिश्य सखी भगिनी सामान्य संस्कृतभारत्यां भगिनी भगिनी इति वयं संबोधनं कुर्मः सामान्यं सामान्यतया भोः सर्वत्र भोः भवति अयि भोः आदरसूचनार्थं नाम सूचकपदेन सह पुल्लिङ्गे प्रायः वर्य वर्यः वर्य भवति महोदय महोदय ए महोदय ए महाशय महाभागः महाभागः भवति ए महाभाग शब्दः योज्यन्ते महाभागः पदं प्रथमाविभक्ति एकवचने महाभाग महाशय संबोधने महाशय विसर्गस्य लोपः अनन्तरं यथा राजेशवर्य राजेशवर्यः पदं राजेशवर्य संबोधनं सुधीर महोदयः सुधीरः महोदयः पदं भवति सुधीर महोदय इति संबोधने महोदय सुधीरः सुधीर भवति महोदयः महोदय भवति विसर्गस्य लोपः भवति राकेश महाशय आशुतोष महाभाग ये सर्वं पुल्लिङ्गे स्त्रीलिङ्गे प्रायः वर्या महोदया भगिनी शब्दाः योज्यन्ते अत्र वर्या भवति चेत् अत्र संबोधन आकारान्ते ये श्रूयते संबोधने किं भवति यथा लतावर्ये रेखा महोदये लक्ष्मी भगिनी सुलभमेव वयम् अत्र पठितवन्तः अपि नामनिर्देशं विना
किमपि नाम न वदामः, केवलं सम्बोधनं भवति चेत् पुल्लिङ्गे सामान्यतया श्रीमन् इति अधिकप्रयोगं वयं कुर्मः। आर्य, अत्र तु तमिळ्नाडु मध्ये आर्यपदं भवति चेत् कष्टं भवति, अतः आर्य इति सम्बोधनं नास्ति अत्र। मान्य, मान्ये अपि कुर्वन्ति, अनन्तरं श्रीमन् इति सामान्यतया श्रीमन् इति सम्बोधनं कुर्वन्ति, श्रीमन् आगच्छ स्वागतं। स्त्रीलिङ्गे सामान्यतया वयं भगिनी इति वदामः। आर्येपि सम्बोधनं शुद्धम्, आर्य आर्ये, किन्तु तत्र अत्र तु वैशिष्ट्यम् अस्ति। आर्य शब्दं श्रुत्वा केचन जनानां रक्तम् उष्णं भवति, अतः प्रयोगः न भवति। महोदय, महोदय एक सन्देहः अस्ति महोदय, क्षम्यतां। भोः इति पदस्य प्रयोगं पुल्लिङ्गे एव भवति वा, स्त्रीलिङ्गे अपि भवति वा? भोः पुल्लिङ्गेपि भोः, स्त्रीलिङ्गे अपि भोः शुद्धम्। अस्तु महोदय। सामान्यतया भोः, पुल्लिङ्गे अपि भोः भवितुमर्हति, स्त्रीलिङ्गे अपि भोः भवितुमर्हति। महोदय, ऐ भोः इत्युक्ते किम्? समाये सम्बोधनमिति ऐ रे सर्वं वदन्ति किल, अतः विशेष अर्थः इति किमपि। रे रे तस्य कः अर्थः, हे तस्य कः अर्थः, सम्बोधनम् इति शब्दः एव। तमिळ् भाषायाम् अपि अस्ति वा, ये ए ये किमपि अर्थः अस्ति वा, अस्तु तादृशमेव। अत्र नाम निर्देशानां विना मान्य, आर्य, श्रीमन्, मान्ये, आर्ये, भगिनी। अनन्तरम् अत्र सम्बोधनरूपाणि दत्तानि। पुत्रः, पुत्र, पुत्रौ, पुत्राः। अत्र पश्यतु, द्विवचने किमपि भेदः नास्ति। यत् सर्वम् अत्र सम्बोधनम् इति सूचयितुम् अत्र आश्चर्यचिह्नं दत्तमस्ति। केन कारणेन अत्र एतत् पुत्रद्वयं भवति चेत् हे पुत्रौ इति एव सम्बोधनं भवति, हे पुत्राः इति एव सम्बोधनं भवति, हे पुत्र इति सम्बोधनं भवति एकः भवति चेत्। मान्या, मान्ये, किन्तु द्वितीया विभक्ति मध्ये मान्ये एव भवति, सम्बोधनम् अपि समानम् इति कारणात् तत्रापि मान्या, मान्ये, मान्याः। अतः अत्रापि मान्ये, मान्ये, मान्याः। सम्बोधने मान्ये एकवचनेपि मान्ये, द्विवचनेपि मान्ये, सन्दर्भदृष्ट्या वयम् अवगच्छामः अत्र एका भगिनी अस्ति वा अथवा भगिनीद्वयम् अस्ति वा इति। अनन्तरम् अम्बा, अत्र अम्ब पश्यतु, अम्ब, अम्बे, अम्बाद्वयं भवति चेत् अम्बे, अम्बाद्वयं भवति चेत् अम्बे शुद्धमेव, किन्तु एक सामान्यतया अत्र एका अम्बा एव भवति, सर्वदा बालिका अथवा बालकः अम्बे अम्बे इति न वक्तव्यम्, अम्ब अम्ब इति एव वक्तव्यम्। अम्बाद्वयं भवति चेत् अम्बे। अनन्तरम् अम्बाः। लक्ष्मीः, लक्ष्मी, अत्र विसर्गः न भवति, अत्र पश्यतु लक्ष्मी, लक्ष्मी, लक्ष्म्यौ, लक्ष्म्यः। गौरी, दीर्घ इकारः ह्रस्व, गौरी। पुनः अत्र विसर्गं न स्थापयतु, गौरी, गौर्यौ, गौर्यः। पिता, पितः, पितरौ, पितरः। माता, मातः, मातरौ, मातरः। गुरुः, हे गुरो, गुरु, गुरवः। मित्रं, मित्र, मित्रे, मित्राणि। मुनिः, मुने, मुनी, मुनयः। मन्त्री, मन्त्री पदं नकारान्त प्रातिपदिकं, मन्त्रिन् मन्त्री भवति। शास्त्रिन्, शास्त्री, दीर्घ ईकारः अस्ति इति कारणात् शास्त्री सर्वे महिलाः इति न चिन्तयन्तु, शास्त्रिन् शास्त्री भवति। मन्त्रिन् मन्त्री, मन्त्री एक पुल्लिङ्गपदं, मन्त्रिणी एव स्त्रीलिङ्गपदम्। अतः मन्त्री भवति दीर्घ ईकारान्त इति न, एतत् पदस्य रूपमेव प्रातिपदिकं दृष्ट्वा एव वयं वक्तुं शक्नुमः एतत् नकारान्तप्रातिपदिकम्। अतः यदा नकारान्तप्रातिपदिकं भवति तदा तदेव प्रातिपदिकमेव इदानीं सम्बोधनरूपं स्वीकरोति। मन्त्रिन्, हे मन्त्रिन्, हे राजन्, राजन् प्रातिपदिकं तदेव राजा भवति, किन्तु सम्बोधने हे राजन्, हे मन्त्रिन् तादृशं भवति। मन्त्री, मन्त्रिन्, मन्त्रिणौ, मन्त्रिणः। राजा, राजन्, राजानौ, राजानः, तत्र भेदः एव नास्ति, प्रथमाविभक्तिरूपमेव भवति, हे राजानौ, हे राजानः। अत्र श्रीमान्,
तद् तकारान्तं श्रीमत् प्रातिपदिकं तद् सम्बोधने श्रीमान् न भवति श्रीमन् भवति अकारः दीर्घ आकारः न भवति ह्रस्व अकारः भवति श्रीमन् हे श्रीमन् श्रीमन्तौ श्रीमन्तः अभ्यासः छात्रः छात्र छात्रौ छात्राः सरस्वती ह्रस्व लिखतु सरस्वती अनन्तरं सरस्वत्यौ सरस्वत्यः अम्बा अम्ब अम्बे अम्बाः मित्रं मित्र मित्रे मित्राणि पुत्री पुत्री पुत्र्यौ पुत्र्यः मुनिः मुने मुनि मुनयः दीर्घ मुनि संबोधने द्विवचनं बानुः बानो बानु बानवः माता मातः मातरौ मातरः भ्राता हे भ्रातः भ्रातरौ भ्रातरः हरिः हरे हरे कृष्ण हरे सर्वं संबोधनमेव हरे कृष्ण हरे भी संबोधनं कृष्ण भी संबोधनं हरि हरयः विष्णुः विष्णो ऊ भवति ओ भवति विष्णुः विष्णो विष्णु विष्णवः अनन्तरम् आवरणे अभ्यासः अस्ति लिखितानां शब्दानां संबोधनरूपैः वाक्यानि पूरयन्तु अत्र अम्बा दत्तमस्ति अम्ब लिखतु अम्ब आगच्छतु मां पाठयतु मित्रं मित्र भवान् मया सह कदा आगमिष्यति पुनः मित्रं दत्तमस्ति मित्र वयं मिलित्वा एव अभ्यासार्थं गमिष्यामः पिता पितः तत्र भवतु अत्र मस्तके स्थापयतु ऋकारान्तः भवति चेत् तत्र एव विसर्गः श्रूयते पिता पितः भ्राता भ्रातः माता मातः तादृशं भवति अनन्तरं पुत्री स्वपुत्री पुत्री उत्तिष्ठतु भगिनी भगिनी ह्रस्वम् अहं त्वया सह एव क्रीडिष्यामि विवेकः विवेक अत्र आगत्य इदं पत्रं पठ शिष्यः शिष्य अधुना श्लोकस्य भावं स्पष्टीकुरु अनन्तरं शिक्षिका शिक्षिका शिक्षिके आकारं स्त्रीलिङ्गे एकारः श्रूयते संबोधने शिक्षिके सर्वे बालाः सभागारे सन्ति सभागारः इत्युक्ते आडिटोरियं सभागारः सभागार आडिटोरियं सभागारे सन्ति कविः कवे एकां कवितां श्रावयतु कृपया सरस्वती हे सरस्वती भवती माम् अनुगृह्णातु बन्धुः हे बन्धो मम गृहम् आगच्छतु भ्राता भ्राता अस्ति अतः भ्रातः आवां संस्कृतभारतीं कदा गमिष्यावः गुरुः गुरो कृपया अस्य पाठस्य विवेचनां करोतु विवेचनाम् इत्युक्ते किं चर्चां करोतु पाठयतु विश्लेषणं करोतु तादृशत्वे महोदयः ए महोदय सर्वे जनाः कुत्र गताः अत्र कोष्ठकतः वचनानुसारं संबोधनरूपाणि पृथक् कुर्वन्तु एकवचनरूपं द्विवचनरूपं बहुवचनरूपम् इति पृथक् करोतु इति अत्र अभ्यासः अत्र मीमांसे महोदय महोदय प्रश्न 13 भ्राता भ्रातरौ भवितुम् अर्हति न भ्राता एव दत्तमस्ति किल एकवचने अत्र आवां दत्तमस्ति खलु अत्र अहमपि मम न कथम् अत्र भ्राता अस्ति अनन्तरं तस्य अनुजः अस्ति द्वयं मिलित्वा गच्छति कीदृशवाक्यं भवति आवामेव भवति किल अस्तु अस्तु महोदय अस्तु धन्यवादः अत्र पश्यतु यत् पदम् आवरणे दत्तं तस्य एव परिवर्तनं करणीयम् अत्र सर्वदा एक अवधानं भवतु ईदृश अभ्यासेषु अत्र पदं पुल्लिङ्गे अस्ति वा स्त्रीलिङ्गे अस्ति वा नपुंसकलिङ्गे अस्ति वा पुनः अत्र अकारान्तः वा इकारान्तः वा उकारान्तः वा ऋकारान्तः वा पुनः एकवचने अस्ति वा बहुवचने अस्ति वा द्विवचने अस्ति वा सर्वं दृष्ट्वा उचितपदस्य प्रयोगः करणीयः स्पष्टम् अत्र भ्राता एकवचने अस्ति इति कारणात् भ्रातः एव
आवाम् इत्युक्ते वाक्यम् अन्यः वदति तस्य सहोदरः वदति भ्राता इति वदति इति कारणात् सः ज्येष्ठः अपि भवितुमर्हति कनिष्ठः अपि भवितुमर्हति मीमांसे मीमांसा स्त्रीलिङ्गपदम् अतः एकवचने संबोधने किं भवति मीमांसे लता लते पुनः द्विवचने अपि समानं भवति मीमांसा मीमांसे मीमांसाः अतः संबोधन समान द्विवचने समानम् अस्ति कारणात् मीमांसे एकवचने अपि संबोधने अस्ति द्विवचने अपि समान रूपं भवति अतः अत्र एकवचनं द्विवचनम् इति लेखनीयम् यथा लते लते एकवचन संबोधनं लते द्विवचन संबोधनमपि लते एव भवति लता लते लताः लते द्विवचने लते रूपमेव अस्ति अतः अत्र संबोधने द्विवचन रूप परिवर्तनं नास्ति इति कारणात् पुनः अत्र लते एव भवति अतः लते इति यदा वदामः तदा एका बालिका लता अस्ति चेदपि लते लता यस् लता पी लता भवति चेदपि लते एव भवति मीमांसे एकवचने द्विवचने संबोधनं विवेक एकवचनं श्रीमन्ने एकवचनं गुरवः बहुवचनं बन्धो एकवचनं सर्वं संबोधनमेव बन्धो एकवचनं अध्यापिकाः बहुवचन संबोधनं मातरौ द्विवचन संबोधनं कवि द्विवचन संबोधनं भगिन्यौ द्विवचन संबोधनं भ्रातरः बहुवचन संबोधनं पुत्र्यौ द्विवचन संबोधनं मित्राणि बहुवचन संबोधनम् अत्र लेखनीयम् एकवचने द्विवचने बहुवचने पृथक् कृत्वा अत्र लिखन्तु अस्माकं कार्यमेव नास्ति चित्वा अत्र लेखनीयम् इति एव इदानीं पाठः समाप्तः अस्तु इदानीं समयः अपि गतः किमपि सन्देहः अस्ति चेत् पृच्छन्तु अस्तु महोदय एकः सन्देहः अस्ति मम अस्ति चेत् पृच्छतु इदानीं भवती किमपि अवगतवती गच्छामि तात इति सम्बोधनरूपप्रयोगं बहूनि स्थानानि अहं दृष्टवती तात इति पदस्य विशेष अर्थम् अस्ति वा तात पिता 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 श्वः वर्गः भविष्यति सर्वे कृपया अभ्यासं कुर्वन्तु अस्माकं लक्ष्यं वयं सन्तोषेण संस्कृतं पठामः अरे परीक्षा आगता मम भीतिः भगवान् श्रीकृष्णः उक्तवान् किल राक्षसानां गुणः भयरहितगुणः एव सज्जनानां गुणः अभयम् इति उक्तवान् अभयगुणः अस्ति चेत् वयं सर्वे सज्जनाः अस्माकं मनसि भीतिः भवति चेत् असुरगुणसम्पन्नाः वयं भवामः इति भवति कृष्णः उक्तवान् न वदामि कृष्णः उक्तवान् अतः अस्माकं मनसि कदापि भीतिः न भवतु वदतु भगिनि अच्छमिल्ले अच्छमिल्ले अच्छमिल्लै इति भारती उक्तवान् अच्छमिल्ले एव सज्जनानां गुणः अच्छम् एतद् असुराणां गुणः सज्जनानां गुणः न अतः किमपि भवतु अस्माकं भीतिः मास्तु अहं सम्मुखीकरोमि अहं परीक्षां लिखामि अहं संस्कृतं जानामि पासिटिव् थिङ्किङ्ग् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ